మిత్రులందరికీ నమస్కారం. భక్తి పథం 6457 ఛానల్కు స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నారాయణాయ. అస్మద్గురుభ్యో నమః. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ఓం శ్రీమద్భాగవత మాహాత్మ్యం 6వ అధ్యాయం. సప్తాహ యజ్ఞ విధానాన్ని ఈ అధ్యాయంలో తెలియపరుస్తున్నారు. కుమారావూచుః అథతే సంప్రవక్ష్యామః సప్తాహ శ్రవణే విధిం సహాయైర్వసుభిశ్చైవ ప్రాయః సాధ్యో విధి స్మృతః తైవజ్ఞం తు సమాహూయ ముహూర్తం పృచ్ఛ్య యత్నతః వివాహే యాదృశం విత్తం తాదృశం పరికల్పయేత్. నభస్య అశ్వినోర్జౌ చ మార్గశీర్షః శుచిర్నభాః ఏతే మాసాః కథారంభే శ్రోతॄణాం మోక్షసూచకాః మాసానాం విప్रहेयानि తాని త్యాజ్యాని సర్వథా సహాయాశ్చేతరే తత్ర కర్తవ్యాః సోద్యమాశ్చయే దేశే దేశే తథా సేయం వార్తా ప్రేష్యా ప్రయత్నతః భవిష్యతి కథా ఛాత్ర ఆగంతవ్యం కుటుంబిభిః. దూరే హరికథాః కేచిత్ దూరే చాచ్యుతకీర్తనాః స్త్రియః శూద్రాదయో యే చ తేషాం బోధో యతో భవేత్. దేశే దేశే విరక్తాయే వైష్ణవాః కీర్తనోత్సుకాః తేష్వేవ పత్రం ప్రేష్యం చ తల్లేఖనమితీరితం. సతాం సమాజో భవితా సప్తరాత్రం సుదుర్లభః అపూర్వం రసరూపైవ కథా ఛాత్ర భవిష్యతి. శ్రీభాగవత పీయూషపానాయ రసలంపటాః భవంతశ్చ తథా శీఘ్రం ఆయాత ప్రేమతత్పరాః. నావకాశః కదాచిచ్చేత్ దినమాత్రం తథాపి తు సర్వదా గమనం కార్యం క్షణోత్రైవ సుదుర్లభః. ఏవమాకారణం తేషాం కర్తవ్యం వినయేన చ. ఆగంతుకానాం సర్వేషాం వాసస్థానాని కల్పయేత్. తీర్థే వాపి వనే వాపి గృహే వా శ్రవణం మతం విశాలా వసుధా యత్ర కర్తవ్యం తత్కథాస్థలం. శోధనం మార్జనం భూమేః లేపనం ధాతుమండనం గృహోపస్కరముద్ధృత్య గృహకోణే నివేశయత్. అర్వాక్ పంచాహతో యత్నాదాస్తీర్ణాని ప్రమేలయేత్. కర్తవ్యో మండపస్ప్రోచ్ఛై కదలీషండమండితః. ఫలపుష్పదళైర్విశ్వగ్ వితానేన విరాజితః. చతుర్దిక్షు ధ్వజారోపో బహు సంపద్విరాజితః. ఊర్ధ్వం సప్తైవ లోకాశ్చ కల్పనీయాః సవిస్తరం. తేషు విప్రా విరక్తాశ్చ స్థాపనీయాః ప్రభోజ్య చ. పూర్వం తేషామాసనాని కర్తవ్యాని యథోత్తరం వక్తుశ్చాపి తదా దివ్యం ఆసనం పరికల్పయేత్. ఉదంముఖో భవేద్వక్తా శ్రోతా వై ప్రాంగుఖస్తదా. ప్రాంగుఖశ్చేద్భవేద్వక్తా శ్రోతా చోదంగుఖస్తదా. అథవా పూర్వదిజ్ఞయా పూజ్య పూజకమధ్యతః. శ్రోతॄణామాగమే ప్రోక్త దేశకాలాదికోవిదైః. విరక్తో వైష్ణవో విప్రో వేదశాస్త్ర విశుద్ధికృత్
दृष्टान्तकुशलो धीरो वक्ता कार्योऽति निःस्पृहः अनेकधर्मविभ्रान्ताः स्त्रैणाः पाखण्डवादिनः शुकशास्त्रकथोच्चारे त्याज्यास्ते यदि पंडिताः वक्तुः पार्श्वे सहायार्थम् अन्यः स्थाप्य तथाविधः पंडितः संशयच्छेत्ता लोकबोधनतत्परः वक्त्रा क्षौरं प्रकर्तव्यं दिनादर्वाग्रतापत्ताप्तये अरुणोदये सौ निर्वर्त्यं शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा संध्याध्यं संप्रयत्नतः कथा विघ्न विघ्राताय गणनाथं प्रपूजयेत् पितॄन् संतर्प्यं शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तदा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजा विधिं क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोह गृहीतांगं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीप समन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्न चित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वयं निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं दीनवचः प्रोच्य वक्तारं चादपूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् शुकरूपप्रबोधज्ञः सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वरणं पञ्च विप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यान् तथा कीर्तनकारिणः लोकवित्तधनागार पुत्रचिन्तां व्युदस्य च कथाचित्तः शुद्धमतिः सलभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्री प्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारः सुखावहः हविष्यान्नेन कर्तव्यो ह्येकवारं कथार्थिना उपोष्य सप्तरात्रं वैशक्तिश्चेच्छृणुयात्तदा घृतपानं पयस्पानं कृत्वा वै शृणुयात् सुखम् फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहव्रतीनां पुंसां नियमान् शृणु नारद विष्णुदीक्षा विहीनानां नाधिकारः कथाश्रवे ब्रह्मचर्यमतस्तुप्तिः पत्रावल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्यान्नित्यं कथाव्रती द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रती
कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्छ कदा व्रति वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहतां निन्दां वर्जयेद्यः कदा व्रति रजस्वलान्त्यज म्लेच्छपतितव्रात्यकैस्तदा द्विजद्वित् वेदबाह्यैश्च नवदेद्यः कदा व्रति सत्यं शौचं दयां मौनम् आर्जवं विनयं तथा उदारमानसं तद्वक्त् एवं कुर्यात् कथा व्रति दरिद्रश्च क्षयीरोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पाकाकवन्ध्या च वन्ध्याया च मृतार्भका स्रवद्गर्भा च या नारी तया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिम् उद्यापनमधाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तितः प्रसादतुलसीमाला श्रोतृभ्यश्चाध धीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमःशब्दं शङ्खशब्दं चकारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च धीयतां विरक्तश्चेद्भवेत् श्रोता गीता वाच्या परेहनि गुप्तश्चेत्तदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं तु जुहुयाद्विधिना दशमस्य च प्रायसं मधु सर्पिश्च तिलन्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तो बुधो हौम्यं दद्यात् तत्फलसिद्धये नानाछिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयोः प्रशमार्थं च पठेन्नामसहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः द्वादश ब्राह्मण पश्चात् भोजयेन्मधुपायसैः दध्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने आचार्याय सुधीर्धत्वा मुक्तः स्याद्भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः। कुमारा ऊचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छति श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथाम् सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथाविधि ततो देवं तुष्टुवुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्य भक्तीनां पुष्टतापरा
तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंभृतः। एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः। नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः। अद्य मे भगवान् लब्धः सर्वपापहरो हरिः। श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः। वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते। सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा। तत्राययौ 16 वार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिः चन्द्रमाः। कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः। दृष्ट्वा सदस्याः परमोरुतेजसं सज्जः समुत्थाय ददुर्महासनं। प्रीत्या सुरर्षिस्तमपूजयत्सुखं स्थितो वदत्सं शृणुतामलाङ्गिरम्। श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं। मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोङ्गितकैतवोऽत्र परमो निर्मत्सराणां सतां। वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सज्जो हृज्य वर्ध्यते त्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंसमेवमलं ज्ञानं परं गीयते। यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः। स्वर्गे सच्चे च कैलासे वैकुण्ठे नास्त्ययं रसः। सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत्। प्रह्लादबल्युद्धव फाल्गुणादिभिः वृतः सुरर्षिस्तमपूजयच्च तान्। दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा। भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय। प्रह्लादस्तालधारी तरलगतितया चोद्धवः कांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्तार्जुनोऽभूत्। इन्द्रो वादीन् मृदङ्गं जय जय सुकराः कीर्तने ते कुमाराः। यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव। ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम्। अलौकिकं कीर्तनमेतदीक्ष्य हरिः प्रसन्नोऽपि वचो ब्रवीत्तत्। मत्तो वरं भाववृताद्वृणुध्वं प्रीतः कथाकीर्तनतोऽस्मि साम्प्रतम्। श्रुत्वेति तद्वाक्यमतिप्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरे ते। नगाः गाधासु च सर्वभक्त्यैः येभिस्त्वया भाव्यमिति प्रयत्नात्।
मनोरथोऽयं परिपूरणीयः तदेति चोक्त्वान्तरधीयताच्युतः। ततो नमत्तच्चरणेषु नारदः तथा शुकादीनपि तापसांश्च अथ प्रहृष्टाः परिनष्टमोहाः सर्वे ययुः पीतकथामृतास्ते भक्तिः सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अतो हरिर्भागवतस्य सेवनात् चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्राह्मैः छिन्दि मे संशयं त्विमम्। सूत उवाच आकृष्णनिर्गमात्रिंशद्वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं शुकोऽकरोत् परीक्षितश्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत् कथां तस्मादपि कलौ प्राप्ते त्रिंशद्वर्षगते सति ऊचुरूर्जेसिते पक्षे नवम्यां ब्रह्मणः सुताः इच्छेतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येक हेतुमिह भक्तिविलासकारी। सन्तः कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरः मन्यन् नृणां न वैष्णवानाम् असारे संसारे विषयसङ्गाकुलधियः क्षणार्धं क्षेमार्धं पिबत शुकगाधातुलसुधां किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परीक्षित्साक्षी यच्छ्रवणगत मुक्त्युक्तिकथने रसप्रवाहसंस्थेन श्रीशुकेनेरिता कथा कंठे संबध्यते येन स वैकुंठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति शुककथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतोः द्वादशस्कन्धसारम् एतां यो नियता तया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यग्विधि करणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। इति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये षष्ठोऽध्यायः। ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। ओम तत्सत्। सर्वे जनाः सुखिनो भवन्तु।